ह्रीं पद्मप्रभो देवाय नमः। ॐ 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 ह्रीं पद्मप्रभो नमस्तुभ्यं मम सूर्यग्रहदोषनिवारणं कुरु कुरु स्वाहा। ॐ ह्रीं पद्मप्रभो नमस्तुभ्यं मम सूर्यग्रहदोषनिवारणं कुरु कुरु स्वाहा। ॐ ह्रीं पद्मप्रभो नमस्तुभ्यं मम सूर्यग्रहदोषनिवारणं कुरु कुरु स्वाहा। ॐ ह्रीं पद्मप्रभो नमस्तुभ्यं मम सूर्यग्रहदोषनिवारणं कुरु कुरु स्वाहा। ॐ ह्रीं पद्मप्रभो नमस्तुभ्यं मम सूर्यग्रहदोषनिवारणं कुरु कुरु स्वाहा। ॐ ह्रीं पद्मप्रभो नमस्तुभ्यं मम सूर्यग्रहदोषनिवारणं कुरु कुरु स्वाहा। ॐ ह्रीं पद्मप्रभो नमस्तुभ्यं मम सूर्यग्रहदोषनिवारणं कुरु कुरु स्वाहा। ॐ नमो रते भगवते श्रीमते पद्मप्रभुतीर्थङ्कराय कुशलयक्षिमनुयक्षि सहिताय ॐ आं क्रूं ह्रीं श्री सूर्यग्रहाय मम दुष्टग्रह कुरु कुरु सर्वशान्तिं कुरु कुरु समृद्धिं कुरु कुरु इष्टसम्पदां कुरु कुरु अनिष्टनिवासनं कुरु कुरु धनधान्य समृद्धिं कुरु कुरु कामङ्गल्य उत्सवं कुरु कुरु हुं फट् स्वाहा। ॐ नमो रते भगवते श्रीमते पद्मप्रभुतीर्थङ्कराय कुशलेक्षमनुसहिताय ॐ आं क्रूं ह्रीं आदित्य महाग्रहाय सर्वग्रह दुष्टरोगनिवारणं कुरु कुरु सर्वशान्तिं कुरु कुरु समृद्धिं कुरु कुरु इष्टसम्पदां कुरु कुरु अनिष्टनिवासनं कुरु कुरु धनधान्य समृद्धिं कुरु कामङ्गल्योत्सवं कुरु कुरु ॐ फट् स्वाहा। ॐ नमो अर्हते भगवते श्रीमते पार्श्वनाथ तीर्थङ्कराय कुशलसहिताय ॐ आं क्रूं ह्रीं आदित्य महाग्रहाय सर्वदुष्टरोगकष्टनिवारणं कुरु कुरु सर्वशान्तिं कुरु कुरु समृद्धिं कुरु कुरु इष्टसम्पदां कुरु कुरु अनिष्टनिवासनं कुरु कुरु धनधान्य समृद्धिं कुरु कुरु कामलोत्सवं कुरु कुरु हुं फट् स्वाहा। ॐ ह्रीं नमो सिद्धानं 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 ॐ ह्रीं नमो सिद्धानम्। ॐ नमो रते भगवते श्रीमन् शांतिनाथाय सकल विघ्नहराय ओम राम ह्रीं रूम राशि अवसा। अपने अपने परिवार का नाम लीजिए। सर्व सूर्य दोष शांतिम कुरु कुरु लक्ष्मी लाभं च कुरु कुरु ह्रीं नमः स्वाहा। ॐ धरणीधर सूर्याय नमः। ॐ ह्रीं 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 धरणीधर सूर्याय नमः। आइए अब जो है चंद्र ग्रह का जाप कर लेते हैं। 9 है इसलिए बहुत लेट हो जाएगा, जल्दी जल्दी कर लेते हैं। ओम राम नमो अरहंताणम ओम ह्रीं ओम राम नमो अरहंताणम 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 ओम राम नमो अरहंताणम। ओम राम ह्रीं रोम राशि अवसमम चंद्रग्रह दोष निवारणम कुरु कुरु स्वाहा। जिनके घरों में अशांति रहती है, मानसिक रोग है, मन के अंदर शांति नहीं, खाते समय शांति नहीं, जगते समय शांति नहीं, चलते समय शांति नहीं, सोते समय शांति नहीं, अशांत में जिनका जीवन है, मंत्र का जाप जरूर करिए। ओम राम ह्रीं रूम रोम राशि अवसमम चंद्रग्रह दोष निवारणम कुरु कुरु स्वाहा। ओम राम ह्रीं रूम रोम राशि अवसमम चंद्रग्रह दोष शांतिम कुरु कुरु स्वाहा। ओम राम ह्रीं रूम राशि अवसमम चंद्रग्रह दोष शांतिम कुरु कुरु स्वाहा। ओम राम ह्रीं रूम राशि अवसमम चंद्रग्रह दोष शांतिम कुरु कुरु स्वाहा। ओम राम ह्रीं रूम रोम राशि अवसा। मम चन्द्रग्रह दोष शान्तिं कुरु कुरु स्वाहा। ओम राम ह्रीं रों रों राशि अवस मम चन्द्रग्रह दोष शान्तिं कुरु कुरु स्वाहा। ओम ह्रीं चंद्र प्रभो नमस्तुभ्यं मम चन्द्रग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं चंद्र प्रभो नमस्तुभ्यं मम चन्द्रग्रह दोष शान्तिं कुरु कुरु स्वाहा। ओम ह्रीं चंद्र प्रभो नमस्तुभ्यं मम चन्द्रग्रह दोष शान्तिं कुरु कुरु स्वाहा। ओम ह्रीं चंद्र प्रभो नमस्तुभ्यं मम चन्द्रग्रह दोष शान्तिं कुरु कुरु। ओम ह्रीं चंद्र प्रभो नमस्तुभ्यं मम चन्द्रग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ओम नमो भगवते चंद्र प्रभोजनेन्द्राय विजयेक्षुज्वालामनेक्ष सहिताय। ओम आं क्रों ह्रीं रः सोम महाग्राय मम दुष्टरोग कष्ट निवारणं कुरु कुरु सर्वशान्तिं च कुरु कुरु पट् स्वाहा। ओम नमो रते भगवते श्री चंद्र प्रभु तीर्थंकराय विजयक्ष ज्वालामनेक्ष सहिताय। ओम आं क्रों ह्रीं सोम महाग्राय मम दुष्टरोग कष्ट निवारणं सर्वशान्तिं कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते चंद्र प्रभु तीर्थंकराय विजयक्ष ज्वालामनेक्ष सहिताय। ओम आं क्रों ह्रीं सोम महाग्राय मम दुष्टरोग कष्ट निवारणं सर्वशान्तिं च कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते चंद्र प्रभु तीर्थंकर विजय ज्वालामनेक्ष सहिताय। ओम आं क्रों ह्रीं सोम महाग्राय दुष्टरोग कष्ट निवारणं कुरु कुरु सर्वोपद्रव शान्तिं कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते चंद्र प्रभु तीर्थंकर विजय ज्वालामनेक्ष सहिताय। ओम आं क्रों ह्रीं सोमाग्राय मम दुष्टरोग कष्ट निवारणं सर्वशान्तिं कुरु कुरु हुं पट् स्वाहा। ओम ह्रीं चंद ओम राम ह्रीं रूं रों राशि अवसा मम सर्व चंद्रदशा अंतर्दशा प्रत्यंतरदशा सूक्ष्म दशा दोष निवारणं कुरु कुरु स्वाहा। ओम राम ह्रीं रूं रों राशि अवसा चंद्रदशा अंतर्दशा प्रत्यंतरदशा सूक्ष्म दशा सर्व चंद्र दोष निवारणं कुरु कुरु स्वाहा। ओम राम ह्रीं रूं रों राशि अवसा सर्व चंद्र अंतर्दशा प्रत्यंतरदशा दोष निवारणं कुरु कुरु स्वाहा। ये सारे मंगल ग्रह से होता है। और डर लगता है, भय लगता है, मरने का डर लगता है, एक्सीडेंट का डर लगता है, जीने के अंदर पता नहीं क्या हो जाए, ऐसे मन के अंदर हमेशा भया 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 भय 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 होता है। उन सभी के लिए मंत्र बहुत जरूरी है। हाथ जोड़िए। ओम नमो रते भगवती वासुपूज्य तीर्थंकराय षण्मुखेक्ष गांधारेक्ष सहिताय। ओम आं क्रों ह्रीं मंगल महाग्रह दुष्ट रोग, अपने नाम लीजिए, दुष्ट ग्रह रोग कष्ट निवारणं कुरु कुरु सर्वशान्तिं च कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवती वासुपूज्य तीर्थंकराय षण्मुखेक्ष गांधारेक्ष सहिताय। ओम आं क्रों ह्रीं मंगल महाग्राय मम दुष्ट रोग कष्ट निवारणं सर्वशान्तिं च कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते वासुपूज्य तीर्थंकराय षण्मुखेक्ष गांधारेक्ष सहिताय। ओम आं क्रों मंगलग्राय मम दुष्ट रोग कष्ट निवारण सर्वशान्तिं कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते वासुपूज्य तीर्थंकराय षण्मुखेक्ष गांधारेक्ष सहिताय। ओम आं क्रों ह्रीं मंगल महाग्रह दुष्ट रोग कष्ट निवारण सर्वशान्तिं कुरु कुरु ह्रीं वषट् नमः स्वाहा। ओम नमो रते भगवते वासुपूज्य तीर्थंकर षण्मुखेक्ष गांधारेक्ष सहिताय। ओम आं क्रों ह्रीं मंगलग्राय सर्व दुष्ट रोग कष्ट निवारण सर्वशान्तिं कुरु कुरु हुं पट् स्वाहा। ओम राम ह्रीं रूं राशि अवसा सर्व मंगल ग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम राम ह्रीं रूं राशि अवसा मंगल ग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम राम ह्रीं रूं राशि अवसा मंगल ग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम राम ह्रीं रूं रों राशि अवसा मंगल ग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम राम ह्रीं रूं राशि अवसा मंगल ग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम राम ह्रीं रूं राशि अवसा मंगल ग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं नमो सिद्धानम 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 ओम ह्रीं नमो सिद्धानम। ओम राम ह्रीं रूं रों राशि अवसा मंगल दशा अंतर्दशा प्रत्यंतर्दशा दोष निवारणं कुरु कुरु स्वाहा। ओम राम ह्रीं रों रों मंगल दशा सर्व दोष निवारणं कुरु कुरु स्वाहा। बुध ग्रह, व्यापार जिनके नहीं हो रहे हो, बुद्धि जिनके कम हो, जिनके परिवार में समृद्धि नहीं आ रही हो, भरभराट नहीं हो रहा हो, उसके लिए मंत्र। ओम नमो रते भगवते श्री मल्लीनाथ तीर्थंकराय कुबरेक्ष प्राजित क्षेताय। ओम आं क्रीं बुधग्रहाय मम सर्व दुष्टरोग निवारणं कुरु शान्तिं च कुरु हुं फट् स्वाहा। ओम नमो रते भगवते मल्लिना तीर्थंकृपारेक्षया प्राजितेक्षे सहिताय ओम आं क्रूं ह्रीं बुधग्रहाय मम दुष्टरोग निवारणं सर्वशान्तिं कुरु कुरु हुं फट् स्वाहा। ओम नमो रते भगवते मल्लिना तीर्थंक कुबेर प्राजितेक्षेताय ओम आं क्रूं बुधग्रहाय सर्वदुष्टरोग निवारणं कुरु कुरु हुं फट् स्वाहा। ओम नमो रते भगवते मल्लिना तीर्थंकराय कुबेरेक्षा प्राजितेक्षेताय ओम आं क्रूं ह्रीं बुद्धमाग्रहाय मम दुष्टरोग निवारणं सर्वशान्तिं कुरु कुरु हुं फट् स्वाहा। ओम नमो रते भगवते मल्लिना तीर्थंक प्राजितेक्षेताय ओम आं क्रों ह्रीं बुद्धग्रामो दुष्टरोग निवारणं सर्वशान्तिं कुरु कुरु हुं फट् स्वाहा। ओम नमो रते भगवते मल्लिना तीर्थंक कुबेरेक्षा प्राजितेक्षेताय ओम आं क्रों बुद्धग्राम दुष्टरोग निवारणं सर्वशान्तिं कुरु कुरु हुं फट् स्वाहा। ओम ह्रीं ओम ओम राम ह्रीं रूं राशि अवसा बुधग्रह दोष निवारणं कुरु कुरु स्व। ओम राम ह्रीं रूं राशि अवसा बुधग्रह दोष निवारणं कुरु कुरु स्व। ओम राम ह्रीं रूं राशि अवसा बुधग्रह दोष निवारणं कुरु कुरु स्व। ओम राम ह्रीं रूं राशि अवसा बुधग्रह दोष निवारणं कुरु कुरु स्व। ओम राम ह्रीं रूं राशि अवसा बुधग्रह दोष निवारणं कुरु कुरु स्व। ओम राम ह्रीं रूं राशि अवसा बुधग्रह दोष निवारणं कुरु कुरु स्व। ओम राम ह्रीं रोम रोम राशि अवसा बुधग्रह दोष निवारणं कुरु कुरु स्वाहा। जिनके भूमि की समस्या है, जमीन जायदाद की समस्या है और घरों के अंदर धन धान्य रिद्धि सिद्धि नहीं हो पाती है, जिनकी प्रगति कुंठस्थ हो चुका है, वह गुरु ग्रह दोष निवारण के लिए ओम नमो रते भगवते महावीर तीर्थंकराय मातंग एक्सरसाइज ओम आं क्रों ह्रीं गुरु महाग्रहाय सर्व दुष्ट रोग कष्ट निवारणं कुरु कुरु ओम पट स्वाहा। ओम नमो रते भगवते ते वर्धमान तीर्थंकराय मातंग सिद्धायिनी एक्सरसाइज ओम आं क्रों गुरु महाग्रहाय दुष्ट रोग कष्ट निवारण सर्व शांतिं च कुरु कुरु ओम पट स्वाहा। ओम नमो रते भगवते वर्धमान तीर्थंकराय मातंग क्षेत्राय सिद्धायां क्रों ह्रीं गुरु महाग्रहाय दुष्ट रोग कष्ट निवारण सर्व शांति कुरु कुरु ओम पट स्वाहा। ओम नमो रते भगवते वर्धमान तीर्थ मातंग क्षेत्राय ओम आं क्रों ह्रीं गुरु ग्रहाय दुष्ट रोग कष्ट निवारण सर्व शांतिं कुरु कुरु ओम पट स्वाहा। ओम नमो रते भगवते श्री वर्धमान तीर्थंकर मातंग क्षेत्राय क्षेत्राय ओम आं क्रों गुरु महाग्रहाय मम दुष्ट रोग कष्ट निवारण सर्व शांतिं कुरु कुरु ओम पट स्वाहा। ओम ह्रीं महावीर प्रभु नमस्तुभ्यं मम गुरुग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं महावीर प्रभु नमस्तुभ्यं मम गुरुग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं महावीर प्रभु नमस्तुभ्यं मम गुरुग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं महावीर प्रभु नमस्तुभ्यं मम गुरुग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं महावीर प्रभु नमस्तुभ्यं मम गुरुग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं महावीर प्रभु नमस्तुभ्यं मम गुरुग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं महावीर प्रभु नमस्तुभ्यं मम गुरुग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं ओम राम ह्रीं रोम राशि अवसा मम सर्व गुरुग्रह दोष निवारणं कुरु कुरु स्वाहा। शुक्र ग्रह दोष निवारक ओम नमो रते भगवते पुरुषोत्तम तीर्थंकर मातांग्य अजित यक्षाय महाकाली यक्ष सहिताय ओम आं क्रों शुक्र महाग्रह दुष्ट रोग कष्ट निवारण सर्व शांतिं च कुरु कुरु हुं फट् स्वाहा। ओम नमो रते भगवते पुरुषोत्तम तीर्थंकराय अजित यक्ष महाकाली यक्ष सहिताय ओम आं क्रों ह्रीं शुक्र महाग्रह दुष्ट रोग कष्ट निवारण सर्व शांतिं च कुरु कुरु हुं फट् स्वाहा। ओम नमो रते भगवते पुरुषोत्तम तीर्थंकराय माता अजित यक्षाय महाकाली यक्ष सहिताय ओम आं क्रों ह्रीं शुक्र ग्रह दुष्ट रोग कष्ट निवारणं कुरु कुरु सर्व शांतिं च कुरु कुरु हुं फट् स्वाहा। ओम नमो रते भगवते पुरुषोत्तम तीर्थंकराय मातंग यक्षाय महाकाली महाकाली यक्ष सहिताय ओम आं क्रों ह्रीं शुक्र महाग्रहाय सर्व दुष्ट रोग कष्ट निवारणं कुरु कुरु सर्व शांतिं कुरु कुरु हुं फट् स्वाहा। ओम नमो रते भगवते पुरुषोत्तम तीर्थंकराय अजित यक्ष महाकाली यक्ष सहिताय ओम आं क्रों ह्रीं शुक्र महाग्रहाय मम दुष्ट रोग कष्ट निवारण सर्व शांतिं कुरु कुरु हुं फट् स्वाहा। ओम ह्रीं पुष्पदंत प्रभु नमस्तुभ्यं मम शुक्र ग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं पुष्पदंत प्रभु नमस्तुभ्यं मम शुक्र ग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं पुष्पदंत प्रभु नमस्तुभ्यं मम शुक्र ग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं पुष्पदंत प्रभु नमस्तुभ्यं मम शुक्रग्रह दोष निवारणं कुरु स्वाहा। ओम ह्रीं पुष्पदंत प्रभु नमस्तुभ्यं मम शुक्रग्रह दोष निवारणं कुरु स्वाहा। ओम ह्रीं पुष्पदंत प्रभु नमस्तुभ्यं मम शुक्रग्रह दोष निवारणं कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ मम सर्व शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ तीर्थंकराय वरुणेक्ष भोरुपणेक्ष सहिताय ओम आं क्रों ह्रीं शनिमाग्राय दुष्टरोगकष्ट निवारणं सर्वशान्तिं च कुरु कुरु पट् स्वाहा। ओम ह्रीं मनुष्यनाथ तीर्थंकराय वरुणेक्ष भोरुपणेक्ष सहिताय ओम आं क्रों शनिग्रह मम दुष्टरोगकष्ट निवारण सर्वशान्तिं च कुरु कुरु पट् स्वाहा। ओम नमो रते भगवते मनुष्यनाथ तीर्थंकर वरुणेक्ष भोरुपणेक्ष सहिताय ओम आं क्रों ह्रीं शनिमाग्राय दुष्टरोगकष्ट निवारणं सर्वशान्तिं कुरु कुरु पट् स्वाहा। ओम नमो रते भगवते मनुष्यनाथ तीर्थंकर वरुणेक्ष भोरुपणेक्ष ओम आं क्रों शनिमाग्राय मम दुष्टरोगकष्ट निवारणं सर्वशान्तिं कुरु कुरु पट् स्वाहा। ओम नमो रते भगवते मनुष्यनाथ तीर्थंकराय वरुणे भौरे सहिताय ओम आं क्रों शनिमाग्राय मम दुष्टरोगकष्ट निवारणं सर्वशान्तिं कुरु कुरु स्वाहा। ओम नमो रते भगवते मनुष्यनाथ तीर्थंकर वरुणेक्ष सहिताय ओम आं क्रों शनिमाग्राय दुष्टरोगकष्ट निवारणं सर्वशान्तिं कुरु कुरु पट् स्वाहा। ओम ह्रीं मनुष्यनाथ जिनेन्द्राय नमः। ओम ह्रीं मनुष्यनाथ जिनेन्द्राय नमः। ओम ह्रीं मनुष्यनाथ जिनेन्द्राय ओम ह्रीं मनुष्यनाथ जिनेन्द्राय नमः। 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 ओम राम ह्रीं रोम रोम राशि अवसा मम मनुष्यनाथ स जिनेन्द्राय मम सर्व शनि दोष निवारणं कुरु कुरु स्वाहा। ओम राम ह्रीं रोम रोम राशि अवसा मम मनुष्यनाथ जिनेन्द्राय मम शनिग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनि दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनि दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनि दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनि दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनि दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं मनुष्यनाथ प्रभु नमस्तुभ्यं मम शनि दोष निवारणं कुरु कुरु स्वाहा। ओम नमो रते भगवते नेमिनाथ तीर्थंकराय सर्वनेक्ष कुष्माणेक्ष सहिताय ओम आं क्रों राहुमाग्राय दुष्टरोगकष्ट निवारणं सर्वशान्तिं च कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते मनुष्यनाथ नेमिनाथ तीर्थंकराय सर्वानेक्ष कुष्माणेक्ष सहिताय ओम आं क्रों ह्रीं राहुग्राय मम दुष्टरोगकष्ट निवारणं सर्वशान्तिं च कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते नेमिनाथ तीर्थंकराय सर्वनेक्ष कुष्माणेक्ष सहिताय ओम आं क्रों ह्रीं राहुग्राय मम दुष्टरोगकष्ट निवारणं सर्वशान्तिं च कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते वरुणेक्ष वर्षगणा ओम आं क्रों शनिमाग्राय दुष्टरोगकष्ट निवारणं सर्वशान्तिं च कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते मनुष्यनाथ पूर्वक सहिताय ओम आं क्रों शनिमाग्राय दुष्टरोगकष्ट सर्वशान्तिं च कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते मनुष्यनाथ तीर्थंकराय वरुणेक्ष भौरभ्रे सहिताय ओम आं क्रों शनिमाग्राय दुष्टरोगकष्ट निवारणं सर्वशान्तिं च कुरु कुरु हुं पट् स्वाहा। ओम ह्रीं नेमिनाथ जिनेन्द्राय नमस्तुभ्यं मम राहुग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं नेमिनाथ प्रभु नमस्तुभ्यं मम राहुग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं नेमिनाथ प्रभु नमस्तुभ्यं मम राहुग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं नेमिनाथ प्रभु नमस्तुभ्यं राहुग्रह दोष निवारणं कुरु कुरु स्वाहा। ओम ह्रीं नेमिनाथ प्रभु नमस्तुभ्यं मम राहुग्रह दोष निवारणं कुरु स्वाहा। ओम ह्रीं नेमिनाथ प्रभु नमस्तुभ्यं मम राहुग्रह दोष निवारणं कुरु कुरु स्वाहा। लास्ट मंत्र है। ओम नमो रते भगवते पार्श्वनाथाय तीर्थंकराय धरणेन्द्र यक्ष सहिताय पद्मावती देवायां क्रों ह्रीं केतु महाग्राय दुष्टरोग कष्टनिवास सर्वशांतिं च कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते पार्श्वनाथ तीर्थंकराय धरणेन्द्र यक्ष पद्मावती यक्ष सहिताय ओम आं क्रों ह्रीं रः केतु महाग्राय दुष्टरोग कष्ट निवारण सर्वशांतिं च कुरु कुरु हुं पट् स्वाहा। ओम नमो रते भगवते पार्श्वनाथ तीर्थंकराय धरणेन्द्र यक्ष पद्मावती यक्षिणी सहिताय ओम आं क्रों ह्रीं केतु महाग्राय सर्वदुष्टरोग कष्ट निवारणं कुरु कुरु स्वाहा। ओम नमो रते भगवते पार्श्वनाथ तीर्थंकराय धरणेन्द्र यक्ष पद्मावती सहिताय ओम आं क्रों ह्रीं केतु दुष्टरोग कष्ट निवारण सर्वशांतिं कुरु कुरु हुं पट् स्वाहा। ओम पार्श्वनाथाय ह्रीं नमः। ओम पार्श्वनाथाय जिनी ह्रीं नमः। ओम पार्श्वनाथाय ह्रीं नमः। ओम पार्श्वनाथाय ह्रीं नमः। ओम पार्श्वनाथाय ह्रीं नमः। ओम पार्श्वनाथाय ह्रीं नमः। सभी लोग हाथ जोड़े, लास्ट मंत्र है। इसके बाद पद्मावती का अलंकार होगा, आरती होगी और आप सभी लोग इसका आनंद लेंगे। ये लास्ट सर्व ग्रह शांति का अंतिम मंत्र है। ओम नमो रते भगवते श्रीमती प्रक्षिणाशीष कुलशाय दिव्य तेजो मूर्ति नमः श्री नवग्रह तीर्थंकराय सर्वग्रह शांत्यर्थाय सर्व पाप प्रनाशनाय सर्व विघ्न विनाशनाय सर्व रोगोपसर्गाप मृत्यु विनाशनाय परक क्षुद्रोपद विनाशनाय सर्व चाम राम विनाशनाय ओम राम ह्रीं रोम राशि समम सर्वग्रह शांतिं कुरु कुरु ह्रीं वषट् नमः स्वाहा।